ओम श्री गुरुभ्यो नमः अथ श्रीमन नारायणीयं द्वादविंशतितमं दशकं अजामिलोपाख्यानम अजामिलो नाम महीसुर अजामिलो नाम महीसुर अजा मही पुरा चरणविभो धर्म धर्म पथान गृह आश्रमी गुरार्गिरा दृष्टवाधीलाकुटा मदाकुला स्वतः प्रशा तुताशय स्वधर्मुत्त्सृज्यत सरमन अधर्म कार्यी दशमीं पुनः दधोना सुते रि समृत्युकाले यमराज किंकरान् भयंकरान् स्त्रीन भिलक्षयन् भिया पुरा मनाक्त्वत् स्मृति वासना बलात् जुहाव नामकं सुतम् दुराशयस्यापि तदा त्वनिर्गतत् त्वदीयनामाक्षरमात्रवैभवात् पुरोभि पेतुर्भवदीयपार्षदाः चतुर्भुजा पीतपटामनोरमाः अमुञ्च सम्पाश विकर्षतो भटान् विमुं

श्रुतिस्मृतिभ्यो विहिता व्रतादयः पुनन्ति पापन्न अनुलन्ति वासनां अनन्त सेवातु निकृन्ततिद्वयि इति प्रभोत्वत् पुरुषा बभाषिरे अनेन भो जन्म सहस्र कृतेषु पापेशवपि कृता यदग्रहीनामभयाकुलो हरेः इति प्रभो त्वत्पुरुषा बभाशिरे नृणामबुद्ध्यापि दत्यघौघान्महिमास्य तादृशः यथाग्निरेधांसि यथौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे इतिर्याम्य भटैरपासृते भवद्भटानां भवद्भटानाञ्च गणे तिरोहिते भवस्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ स्वतिं करा वेदनशंकितो यमः स्वदं न गम्यतामिति स्वकीय भृत्यान शिषिक्ष दुच्छकैहि सदेव वातालयनाथपाहिमा इति श्रीमन्नारायणिये अजामिलोपाख्यानं नाम द्वादविंशतितमं दशकं समाप्तम् नारायण आखिलगुरो भगवन् नमस्ते नारायण आखिलगुरो भगवन् नमस्ते अथ श्रीमान् नारायणीयम् त्रयोविम्शतितमं दशकम् दक्षचरितम् चित्रकेतुपाख्यानंचा प्राज्ये तस्सक्तु भगवन् नपरोहिदक्षा उत्सेवनौ व्यथित सर्ग विवृद्धी कामह आविरब भूविथ तदलसदष्ट बाहु तस्मै वरन्ददितथांच वधू मसिग्नी तस्य आत्मजाstvयुतमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये शापम् भक्तोत्तमस्तु ऋषिरनुग्रहमेव मेने षष्ट्या ततो दुहितृभिस्तृजतः कुलौघान् दौहित्रसूनुरथ तस्य स विश्वरूपः

हते सपत्नी सङ्घैरमुह्य दवशस्तव माययासौ तन्नारदस्तु सममङ्गिरसादयालुः सम्प्राप्य तावदुपदर्श्यसु तस्य जीवम् कस्यास्मि पुत्र इति तस्य गिरा विमोहम् त्यक्त्वा त्वदर्चनविधौ विधौ नृपन्ति न्ययुङ्क्ता स्तोत्रम् च मन्त्रमपि नारदोऽथ लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतिताम् स हि सप्त तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुति सिद्ध गणावृतेन प्रादुर्भवन्न चिरतो नुति बिफ प्रसन्नः दत्वात्म तत्वम अनुगृह्य च लक्ष लक्षम् वर्षाणि हर्षुलमनाः भुवनेषु कामम् सङ्गापयन् गुणगणन्तव सुन्दरीभिः सङ्गातिरेकरहितो ललितञ्चचार अत्यन्तसङ्गविलयाय भवत्पृणन्नः नूनं सरोप्य गिरिमाप्य महत्समाजे तम शंकर परिहसन मैयाभिषेपे शापमोक्षः वृत्रुरगम्य सुरेन्द्रोधी भक्तियात्मतन समरे विचि शत्रोरपि भ्रमम पास गदंते दितिरिन्द्रवधोद्यतापि तान् प्रत्युतेन्द्रसुहृदो मरुतोभिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेव तत्तादृशस्त्वमवमाम् पवनालयेश इति श्रीमन्नारायणीये दक्षचरितं चेति त्रयोविंशतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते